नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्मा। अद्य वयं चंपूकाव्यस्य नवमभागस्य विषये आलोचनां कुर्मः। एतस्य नवमभागस्य चंपूकाव्यस्य विषयस्य नाम भवति कीर्तिकौमुदी चंपूः सोमेश्वरदेवाः। तर्हि अयान्तु विषयारंभं कुर्मः। कीर्तिकौमुदी एकं चंपूकाव्यं भवति। कीर्तिकौमुदी चंपूकाव्यं सोमेश्वरदेवाः अरचयत्। सोमेश्वरदेवस्य समयः 1227 विक्रमाब्दात् परम् आसीत्। कीर्तिकौमुद्यां वस्तुपालस्य चरित्रं चित्रितमस्ति। वस्तुपालः वीरधवलस्य मन्त्री आसीत्। कीर्तिकौमुद्याः नायकः वस्तुपालः भवति। कीर्तिकौमुद्याः प्रधानरसः वीररसः अस्ति। कीर्तिकौमुद्याः प्रधाना वृत्तिः कैशिकी वृत्तिः भवति। कीर्तिकौमुद्यां प्रधानगुणाः ओजोगुणाः भवति। सोमेश्वरदेवाः गुर्जरदेशीय अथवा गुजरातदेशीय आसीत् इति केचित् अनुमानं कुर्वन्ति। अद्य एतावत्पर्यन्तं नवमभागस्य विषये आलोचनां वयं कृतवन्तः। श्वः दशमभागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।